कृष्णो रक्षतु नो जगत्त्रयगुरुः कृष्णं नमस्याम्यहम्। कृष्णेनामरशत्रवो विनिहताः कृष्णाय तस्मै नमः। कृष्णादेव नमस्तितं जगदिदं कृष्णस्य दासोऽस्म्यहम्। कृष्णादेव समुत्थितं जगदिदं कृष्णस्य दासोऽस्म्यहम्। कृष्णे तिष्ठति सर्वमेतदखिलम्, हे कृष्ण रक्षस्व माम्। नमामि नारायणपादपङ्कजम्, करोमि नारायणपूजनं सदा। वदामि नारायणनाम निर्मलम्, स्मरामि नारायणतत्त्वमव्ययम्। श्रीनाथ नारायण वासुदेव, श्रीकृष्णभक्तप्रियचक्रपाणे, श्रीपद्मनाभाच्युतकैटभारे, श्रीरामपद्माक्ष हरे मुरारे। कृष्णो रक्षतु नो जगत्त्रयगुरुः कृष्णं नमस्याम्यहम्। कृष्णेनामरशत्रवो विनिहताः कृष्णाय तस्मै नमः। कृष्णादेव नमस्तितं जगदिदं कृष्णस्य दासोऽस्म्यहम्। कृष्णादेव समुत्थितं जगदिदं कृष्णस्य दासोऽस्म्यहम्। कृष्णे तिष्ठति सर्वमेतदखिलम्, हे कृष्ण रक्षस्व माम्। नमामि नारायणपादपङ्कजम्, करोमि नारायणपूजनं सदा। वदामि नारायणनाम निर्मलम्, स्मरामि नारायणतत्त्वमव्ययम्। श्रीनाथ नारायण वासुदेव, श्रीकृष्णभक्तप्रियचक्रपाणे, श्रीपद्मनाभाच्युतकैटभारे, श्रीरामपद्माक्ष हरे मुरारे। कृष्णो रक्षतु नो जगत्त्रयगुरुः कृष्णं नमस्याम्यहम्। कृष्णेनामरशत्रवो विनिहताः कृष्णाय तस्मै नमः। कृष्णादेव नमस्तितं जगदिदं कृष्णस्य दासोऽस्म्यहम्। कृष्णादेव समुत्थितं जगदिदं कृष्णस्य दासोऽस्म्यहम्। कृष्णे तिष्ठति सर्वमेतदखिलम्, हे कृष्ण रक्षस्व माम्। नमामि नारायणपादपङ्कजम्, करोमि नारायणपूजनं सदा। वदामि नारायणनाम निर्मलम्, स्मरामि नारायणतत्त्वमव्ययम्। श्रीनाथ नारायण वासुदेव, श्रीकृष्णभक्तप्रियचक्रपाणे, श्रीपद्मनाभाच्युतकैटभारे, श्रीरामपद्माक्ष हरे मुरारे। कृष्णो रक्षतु नो जगत्त्रयगुरुः कृष्णं नमस्याम्यहम्। कृष्णेनामरशत्रवो विनिहताः कृष्णाय तस्मै नमः। कृष्णादेव नमस्तितं जगदिदं कृष्णस्य दासोऽस्म्यहम्।
कृष्णादेव समुत्थितं जगदिदं कृष्णस्य दासोऽस्म्यहम् कृष्णे तिष्ठति सर्वमेतदखिलम् हे कृष्ण रक्षस्व माम्। नमामि नारायणपादपङ्कजम् करोमि नारायणपूजनं सदा वदामि नारायणनामनिर्मलम् स्मरामि नारायणतत्त्वमव्ययम् श्रीनाथ नारायण वासुदेव श्रीकृष्णभक्तप्रियचक्रपाणे श्रीपद्मनाभाच्युतकैटभारे श्रीरामपद्माक्ष हरे मुरारे। कृष्णो रक्षतु नो जगत्त्रयगुरुः कृष्णं नमस्याम्यहम् कृष्णे नामरशत्रवो विनिहताः कृष्णाय तस्मै नमः। कृष्णादेव नमस्तितं जगदिदं कृष्णस्य दासोऽस्म्यहम् कृष्णादेव समुत्थितं जगदिदं कृष्णस्य दासोऽस्म्यहम् कृष्णे तिष्ठति सर्वमेतदखिलम् हे कृष्ण रक्षस्व माम्। नमामि नारायणपादपङ्कजम् करोमि नारायणपूजनं सदा वदामि नारायणनामनिर्मलम् स्मरामि नारायणतत्त्वमव्ययम् श्रीनाथ नारायण वासुदेव श्रीकृष्णभक्तप्रियचक्रपाणे श्रीपद्मनाभाच्युतकैटभारे श्रीरामपद्माक्ष हरे मुरारे। कृष्णो रक्षतु नो जगत्त्रयगुरुः कृष्णं नमस्याम्यहम् कृष्णे नामरशत्रवो विनिहताः कृष्णाय तस्मै नमः। कृष्णादेव नमस्तितं जगदिदं कृष्णस्य दासोऽस्म्यहम् कृष्णादेव समुत्थितं जगदिदं कृष्णस्य दासोऽस्म्यहम् कृष्णे तिष्ठति सर्वमेतदखिलम् हे कृष्ण रक्षस्व माम्। नमामि नारायणपादपङ्कजम् करोमि नारायणपूजनं सदा वदामि नारायणनामनिर्मलम् स्मरामि नारायणतत्त्वमव्ययम् श्रीनाथ नारायण वासुदेव श्रीकृष्णभक्तप्रियचक्रपाणे श्रीपद्मनाभाच्युतकैटभारे श्रीरामपद्माक्ष हरे मुरारे। कृष्णो रक्षतु नो जगत्त्रयगुरुः कृष्णं नमस्याम्यहम् कृष्णे नामरशत्रवो विनिहताः कृष्णाय तस्मै नमः। कृष्णादेव नमस्तितं जगदिदं कृष्णस्य दासोऽस्म्यहम् कृष्णादेव समुत्थितं जगदिदं कृष्णस्य दासोऽस्म्यहम् कृष्णे तिष्ठति सर्वमेतदखिलम् हे कृष्ण रक्षस्व माम्। नमामि नारायणपादपङ्कजम्
करोमि नारायणपूजनं सदा वदामि नारायणनाम निर्मलम् स्मरामि नारायणतत्त्वमव्ययम् श्रीनाथ नारायण वासुदेव श्रीकृष्णभक्तप्रियचक्रपाणे श्रीपद्मनाभाच्युतकैटभारे श्रीरामपद्माक्ष हरे मुरारे। कृष्णो रक्षतु नो जगत्त्रयगुरुः कृष्णं नमस्याम्यहम् कृष्णेनामरशत्रवो विनिहताः कृष्णाय तस्मै नमः। कृष्णादेव नमस्थितं जगदिदं कृष्णस्य दासोऽस्म्यहम् कृष्णादेव समुत्थितं जगदिदं कृष्णस्य दासोऽस्म्यहम् कृष्णे तिष्ठति सर्वमेतदखिलम् हे कृष्ण रक्षस्व माम्। नमामि नारायणपादपङ्कजम् करोमि नारायणपूजनं सदा वदामि नारायणनाम निर्मलम् स्मरामि नारायणतत्त्वमव्ययम् श्रीनाथ नारायण वासुदेव श्रीकृष्णभक्तप्रियचक्रपाणे श्रीपद्मनाभाच्युतकैटभारे श्रीरामपद्माक्ष हरे मुरारे।